अथ श्री अष्टोत्तर शत सूर्य स्तोत्रम्। श्री धौम्य उवाच सूर्यो अर्यमा भगवतस्ता पूसार्क सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः व्यद्युतो जाठराग्निश्चैर् धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कला काष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः संवत्सर करो अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ता व्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमो नुदः वरुणः सागरोऽसश्च जीमूतो जीवनो रिहा भूताश्रयो भूतपतिः सर्वलोका नमस्कृतः षष्ठा संवर्तको वहिनः सर्वस्या दिरलो लुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रकः प्राणधारकः धनवन्तरिर्धूम्रकेतुर् आदिदेवो दिते सुतः द्वादशात् मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्या मिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं भुवा सुरगण पितृयक्षे पितं ह्यासुरत् निसाचर सिद्ध्यवन्तितं वरकन् कहुतासन् प्रभणः प्रणीपतितोऽस्मि हिताय भास्करम् सूर्योदये यः सुसमाहितः पठेत् स पुत्रराधान् धनरत्न सञ्चलान् लभते जातिस् मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इदम् स्तवन् देव वरस्य यो नरः कीर्तिर्तयेच्छुचि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत् कामान् मनसा यथेप्सितान्। श्री धौम्य उवाच सूर्यो अर्यमा भगवतस्ता
पूसार को सविता रवि गभस्तिमानज कालो मृत्युर्धाता प्रभाकर पृथिव्या पश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पति शुक्रो बुधो अंगारक इंद्रो विवस्वान दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराग्निश्चैर् धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः संवत्सर करो अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ता व्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽस्य जीमूतो जीवनो रिहा भूताश्रयो भूतपतिः सर्वलोका नमस्कृतः षष्ठा संवर्तको वहिनः सर्वस्या दिरलो लुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निसेचिता मनः सुपर्णो भूतादिः शीघ्रकः प्राणधारकः धनवन्तरिर्धूम्रकेतुर् आदिदेवो दिते सुतः द्वादशात् मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्या मिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं भुवा सुरगण पितृयक्षे पितं ह्यासुरत् निसाचर सिद्ध्यवन्तितं वरकन् कहुतासन् प्रभणः प्रणीपतितोऽस्मि हिताय भास्करम् सूर्योदये यः सुसमाहितः पठेत् स पुत्रराधान् धनरत्न सञ्चलान् लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इदं स्तवन् देववरस्य यो नरः कीर्तिर्तयेच्छुचि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत् कामान् मनसा यथेप्सितान् श्रीधौम्य उवाच सूर्यो अर्यमा भगवतस्ता पूसार्क सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च
वायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराग्निश्चैर् धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः संवत्सर करो अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ता व्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमो नुदः वरुणः सागरोऽस्य जीमूतो जीवनो रिहा भूताश्रयो भूतपतिः सर्वलोका नमस्कृतः षष्ठा संवर्तको वहिनः सर्वस्या दिरलो लुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निसेचिता मनः सुपर्णो भूतादिः शीघ्रकः प्राणधारकः धनवन्तरिर्धूम्रकेतुर् आदिदेवो दिते सुतः द्वादशात् मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्या मिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं भुवा सुरगण पितृयक्षे पितं ह्यासुरत् निसाचर सिद्ध्यवन्तितं वरकन् कहुतासन् प्रभणः प्रणीपतितोऽस्मि हिताय भास्करम् सूर्योदये यः सुसमाहितः पठेत् स पुत्रराधान् धनरत्न सञ्चलान् लभते जातिस्मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इदं स्तवन् देववरस्य यो नरः कीर्तिर्तयेच्छुचि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत् कामान् मनसा यथेप्सितान्। श्रीधौम्य उवाच सूर्यो अर्यमा भगवतस्ता पूसार्क सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्वान् दीप्तांशुः
शुचि सौरि शनैश्चर ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः व्याद्युतो जाठराग्निश्चैर् धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः संवत्सर करो अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ता व्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमो नुदः वरुणः सागरोऽसश्च जीमूतो जीवनो रिहा भूताश्रयो भूतपतिः सर्वलोका नमस्कृतः षष्ठा संवर्तको वहिनः सर्वस्या दिरलो लुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता मनः सुपर्णो भूतादिः शीघ्रकः प्राणधारकः धनवन्तरिर्धूम्रकेतुर् आदिदेवो दिते सुतः द्वादशात् मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्या मिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं भुवा सुरगण पितृयक्षे पितं ह्यासुरत् निसाचर सिद्ध्यवन्तितं वरकन् कहुतासन् प्रभणः प्रणीपतितोऽस्मि हिताय भास्करम् सूर्योदये यः सुसमाहितः पठेत् स पुत्रराधान् धनरत्न सञ्चलान् लभते जातिस् मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान् इदं स्तवन् देववरस्य यो नरः कीर्तिर्तयेच्छुचि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत् कामान् मनसा यथेप्सितान् श्रीधौम्य उवाच सूर्यो अर्यमा भगवतस्ता पूसार्क सविता रविः गभस्ति मानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः
व्यद्युतो जाठराग्निश्चैर धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च छपायामस्तथा क्षणः। संवत्सर करो अश्वत्थ कालचक्रो विभावसु पुरुषः शाश्वतो योगी व्यक्ता व्यक्तः सनातनः। कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमो नुदः वरुणः सागरोऽसश्च जीमूतो जीवनो रिहा। भूताश्रयो भूतपतिः सर्वलोका नमस्कृतः षष्ठा संवर्तको वहिनः सर्वस्या दिरलो लुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातु निषेचिता। मनः सुपर्णो भूतादिः शीघ्रकः प्राणधारकः धनवन्तरिर्धूम्रकेतुर् आदिदेवो दिते सुतः। द्वादशात् मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्य मिततेजसः नामाष्टशतकं चेदं प्रोक्तमेतत् स्वयं भुवा। सुरगण पितृयक्षे पितं ह्यासुरत् निसाचर सिद्ध्यवन्तितं वरकन् कहुतासन् प्रभणः प्रणीपतितोऽस्मि हिताय भास्करम्। सूर्योदये यः सुसमाहितः पठेत् स पुत्रराधान् धनरत्न सञ्चलान् लभते जातिस् मरतां नरः सदा धृतिं च मेधा च स विन्दते पुमान्। इदं स्तवन् देववरस्य यो नरः कीर्तिर्तयेच्छुचि सुमनाः समाहितः विमुच्यते शोकदवाग्निसागराल् लभेत् कामान् मनसा यथेप्सितान्।